मुद्रया भद्रया बोधयन्तम् भजेऽहं सदा रामचन्द्रं त्वदन्यं न मन्ये यदा मत्समीपं कृतान्तः समेत्य प्रचण्डप्रकोपैर्भटैर्भीषणे मां तदा विष्करोषि त्वदीयं स्वरूपं सदा प्रणादं सकोदण्डबाणम् निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रभो रामचन्द्र ससौमित्रिणाकैकयीनन्दनेन स्वशक्त्यानुभक्त्या च संसेव्यमान स्वभक्ताग्रगण्यैकमीशैर्मनीषैः अमीशैरनेकैश्च राम प्रसीद नमस्ते नमोऽस्मीश राम प्रसीद प्रसादि प्रकाशं प्रभो मां त्वमेवासि दैवं परं मे यदेकं सुचैतन्यमेतत्त्वदन्यं न मन्ये यतो भूतमेयं प्रियत्वायुतेजो हरिहार्यं चरं चाचरं च नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं नमो जानकीजीवितेशाय तुभ्यं नमः पुण्डरीकाय दाक्षाय तुभ्यं नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलभ्याय तुभ्यं नमो वेदवेद्याय चाद्याय पुंसे नमः सुन्दराय गिरावल्लभाय नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे नमस्ते नमस्ते समस्तप्रपञ्च प्रभोगप्रयोगप्रमाणप्रवीण मदीयं मनस्तत्पदद्वन्द्वसेवां विधातुं प्रवृत्तं सुचैतन्यसिद्धैः क्षीरापि त्वदङ्घ्रि क्षमासङ्गिरेणो प्रसादादि चैतन्यमादत्तराम नरस्वत्पदद्वन्द्वसेवाविधाना सुचैतन्यमेतेति किञ्चित्रमत्र पवित्रं चरित्रं विचित्रं त्वदीयं नरायेश्वरं यन्महं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्यन्त्यलोके सपुण्यः सगण्यः शरण्यो ममायं नरो वेदयो देवचूडामणि त्वां सदाकारमेकं चिदानन्दरूपं मनोवागगम्यं परं धाम राम प्रचण्डप्रतापप्रभावाभिभूत प्रभुधारिवीर प्रभो रामचन्द्र बलं ते कथं वर्ण्यसेतीव भागे यतो खण्डिचण्डीशकोदण्डदण्डम् दशग्रीवमुग्रं सपुत्रं समित्रं सरिदुर्गमध्यस्थरक्षो गणेशं भव